अथ श्रीराधाकृपाकटाक्षस्तोत्रम् मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दिनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रबालज्वालपल्लव प्रभारुणाङ्घ्रिकोमले विराभयस्फुरत्करे प्रभूतसम्प्रदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवम् सुविभ्रमं ससम्भ्रमं दृगन्तबाणपातनै निरन्तरवशीकृतप्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि शारदेन्दुमण्डले विचित्रचित्रसञ्चर चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदादियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज कामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषभावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भिसुस्तनि प्रशस्तमन्दहास्यचूर्ण पूर्णसख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालबालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनील लोचनावलोकने ललल्लन्मिलन्मनोज्ञ मुग्धमोहनाश्रये कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्डके त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदिद्धिति सल्लोलनीलकुन्तळे प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुण प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुळे कवीन्द्रषण्डदण्डिका बरोहसौभगोरुते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जु नूपुरारवस्खल्लत् समाजराजहंसवंश निक्वणाति गौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोक नम्रपदमजार्जिते हिमाद्रिजापुलोमजा विरञ्चिजावरप्रदे अपारसिद्धिवृद्धिदिग्ध सत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी त्रियेश्वरी शुभेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तुते इतीदमद्भुतस्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम्
भवेत्तदैव सञ्चित त्रिरूपकर्मनाशनम् लभेत्तदा व्रजेन्द्रसूनु मण्डलम् प्रवेशनम् राकायम् च सीताष्टम्याम् दशम्यां च विशुद्धमम् एकादश्याम् त्रयोदश्याम् यः पठे साधकः सिद्धि यं यं कामयते कामं तं तं प्राप्नोति साधकः राधा कृपा कटाक्षेण भक्ति स्यात् प्रेमलक्षणा पुरमात्रे नाभिमात्रे रुणमात्रे कण्ठमात्रके राधा कुण्ड जले स्थित्वा यः पठे साधकः सतम् तस्य सर्वार्थ सिद्धि स्यात् वाञ्छितार्थ फलं लभेत् ऐश्वर्यं च लभेत् शक्ष्या दृशा पश्यति राधिकम् तेन शात दक्षिणादेव तुष्टा दत्ति महावरम् येन पश्यति नेत्राभ्यं तद प्रियं श्याम सुन्दरम् नित्यलीला प्रवेशं च ददाति श्रीव्रजाधिपः अतः परतरं प्रायं वैष्णवानां न विद्यते। इति श्री राधाकृपाकटाक्ष स्तोत्रम् सम्पूर्णम्। हरिः ओम् तत्सत्।